शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गैस्तुष्टुवागुं सस्तन्नभिः व्यसेमहि देवहितं जनायुः। ॐ सेनोर्देवीराभिष्टय आप भवन्तु प्रीतये सञ्जोरभिस्रवन्तु नः। ॐ आकृष्णेन रजसा वर्तमानो निवेशय नामत्यमृतं च हिरण्मयेन सविता रथेन देवजाति भुवनानि पश्य। ॐ श्रेयस्ते लक्ष्मी सपत्न्या बहोरात्रे नक्षत्राणि रूपं स्नेजातं विषं निशाणां मेषाणाम्। ॐ पुनस्त्वादित्या रुद्रा वसवः समिधतां गुणार्ब्रह्मणे वसुनेथ सख्यै घृतेन तं तन्नवर्धनस्व तस्य सत्यासन्तो यजमानस्य पन्नकामा।